వందే సంస్కృత మాతరం సంస్కృతమాతరం సుప్రభాతం స్వస్తి ప్లవనామ శ్రీప్లవనామ సంవత్సరక్లదదశమ్యా సోమవాసరస్ తదను ఏకవింశ్విసహస్రతమవర్షస్ జూలై నవదశదినాకస్ వార్త भवतां सर्वेषां हार्दं स्वागतम् इयं संस्कृतभारती तेलङ्गाणा सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका श्रीमतिरजनीप्रिया वार्तासम्पादकः सामलमोहनः अद्यतनवार्ताः प्रपञ्चे विद्यमानाः षोडशदेशाः विश्वस्य रहस्यानि अभिज्ञातुं प्रपञ्चे एव महतीं दि स्क्वेर् किलोमीटर् आर् ए अब्सर्वेटरी नाम ರೇಡಿಯೋ ಮಹಾವಾನ ನಿರೀಕ್ಷಣೀ ಪಶ್ಚಿಮ ಆಸ್ಟ್ರೇಲಿಯರ್ಮ ಗತಸೆ ಕಾರ್ಯಮಾರ್ದತಾಶ್ವನವಶ ಸಹಸ್ರ ಕೋಟಿ ರುಪ್ಯ ವ್ಯಂ ಕೂವಂತ ಸರಿಕಲ್ಪ ಆಗಾಮಿ ನವವಿಶ್ಯುತರಸ್ರತಮವರ್ಷಸಭ್ಯ ಸಪಾಯಿಷ್ಯಂತ भारतस्य सीमाप्रान्तेषु रक्षणव्यवस्थायाः दृढीकरणाय अनतिकाले एव डी आर् डी सहकारेण स्वदेशी एण्टी ड्रोन् तान्त्रिकताम् आनेतुं प्रयत्नं कुर्मः आगामि द्वाविंशत्युत्तरद्विसहस्रतमवर्षस्य अभ्यन्तरे सीमाप्रान्तानां सर्वरिक्तस्थानेषु रक्षणकवचस्य निर्माणं करिष्यामः इति च केन्द्रगृहमन्त्री ಶ್ರೀಮನ್ ಅಮಿತ್ ಶಾ ಮಹೋದಯ ಹ್ಯ ಸೂಚಿತ ಅದ್ಯ ಭಾರತ ವರ್ಷಾಕದಸ ಆರಂಭತೆ ಎಷ್ಟು ಸು ಕೇಂದ್ರಸರ್ವರ್ವರ್ವರ್ವರ್ವಾರದೂತಪ್ರಪತ್ರ ಅನುಮೋದನಾ ಪ್ರಯತ್ನ ಕೋತಿ ಇಂತೂ ಪೆಟ್ರೋಲ್ ನಿತ್ಯವಶ್ಯಕವಸ್ತೂನ ಕೃಷಕ ಪ್ರಪತ್ರ करोनायाः नियन्त्रणं रफेल् विमानानां विवादः चैनासीमा देशस्य आर्थिकस्थितिः इत्यादिषु अंशेषु प्रतिपक्षनायकाः विमर्शनं कर्तुम् अवकाशः अस्ति इति महाराष्ट्रस्य चन्द्रापूर् जनपदे जनोवा ग्रामे अर्चना नाम महिलायाः पुत्रिकाम् अकस्मात् कुतश्चित् आगतः चित्रकः स्वपादेन ताडयित्वा मारयितुं प्रयत्नं कृतवान् आसीत् तस्मिन् समये सा माता धैर्येण चित्रकेण सह युद्धं कृत्वा स्वपुत्रीं रक्षितवती अस्याः धैर्यं दृष्ट्वा सहृदयाः एतां भूरि भूरिप्रशंसन्ति ओडिशाराज्ये विद्यमानानां सर्वविधानां सर्वकारीयपाठशालानां स्वायत्तपाठशालानां च दशमकक्षाछात्राः द्वादशकक्षाछात्राः च चा, अस्य मासस्य षड्विंशतितमदिनाङ्कात् अवश्यं शालां प्रति आगत्य पाठान् श्रुण्युः तदर्थं पाठशालाः उद्घाटयिष्यामः इति राज्यसर्वकारः ह्यः सूचितवान् प्रौद्योगिकविद्यां मातृभाषासु बोधयितुं केन्द्रसर्वकारः प्रयत्कृते सति आन्ध्रप्रदेशस्य मुख्यमन्त्री जगन्महोदयः तेलुगुभाषायाः स्थाने आङ्ग्लम् आनेतुं प्रयत्नं करोति अतः तेलुगुमातृभाषायाः संरक्षणाय वयं सर्वे सङ्घटिताः भवेम इति च भूतपूर्वकेन्द्रमन्त्री श्रीमती पुरन्धरेश्वरीमहोदया ह्यः उक्तवती आसीत् तेलङ्गाणायाः मुख्यमन्त्री श्रीमान् कल्वकुण्ट्लचन्द्रशेखर्राव् महोदयः हरिजनोद्धरणाय आनीतायाः परियोजनायाः नाम तेलङ्गाणादलितबन्धु इत्येवं स्थापितवान् एतां परियोजनाम् अनतिकाले एव हुजुराबाद् निर्वाचनमण्डल्यां प्रयोगरूपेण अनुपालनाय प्रयत्नं कुर्मः एतेन चितेषु शतकुटुम्बेषु एकैकस्मै कुटुम्बाय दशलक्षरूप्यकाणि प्रदास्यामः इति च ह्यः सूचितवान् इति वार्ताः अद्यतनं सुभाषितम् नास्ति परो धर्मः नानृतात्पातकं परं श्रुतिर्हि सत्यं धर्मस्य तस्मात् सर्वं न लोपयेत् भावः सत्यवाक्परिपालनस्य अपेक्षया अन्यः महान् धर्मः नास्ति तथैव असत्यकथनस्य अपेक्षया अपि अन्यत् महत्पापं नास्ति अस्मिन् लोके सत्यवाक्परिपालनमेव परमधर्मः अतः सत्यवचनं कदापि न त्यजेत् इति अस्तु श्वः प्रभाते नूतनवार्ताभिस्सह पुनर्मेलिष्यामः तावत्पर्यन्तं मङ्गलं भवतु धन्यवादाः ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनम्